नमश्चण्डिकायै प्रथमचरितम् प्रथमोऽध्यायः। मधुकैटभवथ सूत उवाच तपस्यन्दं महात्मानं मार्कण्डेयं महामुनिं व्यासशिष्यो महातेजा जैमिनिः पर्यपृच्छत। जैमिनिरुवाच मार्कण्डेय महाप्राज्ञ सर्वशास्त्रविशारद श्रोतुमिच्छाम्यशेषेण देवी माहात्म्यमुत्तमम्। महर्षे कथयोत्पत्तिं चण्डिकायाः सविस्तरं ययेदं सकलं व्याप्तं त्रैलोक्यं सचराचरम्। मार्कण्डेय उवाच सावर्णि सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामयतदुत्पत्तिं विस्तरात् गततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोजिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरधो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयत सम्यक् प्रजाः पुत्राणि वौरसान् बभूव शत्रवो भूपाः कोलाविध्वंसिनस्तथा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः तत स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्त स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापाहृतं तत्रापि स्वपुरे सतः ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी भयमारुह्य जगाम गहनं वनम् स तत्राश्रममद्राक्षीत् द्विजवर्यस्य मेधस प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चिल्सकालं च मुनिना तेन सत्कृत इतश्चेदश्च विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैः धर्मत पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृतां मम भार्यावरारोहा पुत्रश्चातीव शोभन सद्मानि स्वर्गसदृशन्यप्सरप्रतिमाः स्त्रिय अमात्यैस्तैर्बहुमतैः कृतिभिर्नयकोविदैः असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चित सोतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिव तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श स पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्यः प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनः स्वजनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च
दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ताः दुर्वृत्ताः किं नु मे सुताः। राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवत स्नेहमनुबध्नाति मानसम्। वैश्य उवाच एवमेतद् यथा प्राह भवानस्मद्गतं वच किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दञ्च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम्। उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना। मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा। अयं च निकृत पुत्रैर्दारैर्भृत्यैस्तथोज्झित स्वजननेन च संत्यक्तस्तेषु हार्दी तथाप्यति। एवमेष तथाहञ्च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्ताः प्राणिन केचित् रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजाः सत्यं किन्नु तेन हि केवलम्। यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादय ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां। मनुष्याणां च यत्तेषां तुल्यमन्यत्तदुभयोः। ज्ञानेऽपि सति पश्यैतान् पतङ्गाच्छावचञ्जुषु कर्णमोक्षादृतान्मोहात् पीड्यमानानपि क्षुधा। मानुषा मनुजव्याघ्र साभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि। तथापि ममतावर्ते मोहगर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिण। तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः। महामाया हरेश्चैतत्तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादागृह्य मोहाय महामाया प्रयच्छति। तया विसृज्यते विश्वं त्रैलोक्यं सचराचरम्। सैषा प्रसन्ना वरदा नृणां भवति मुक्तये। सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च
किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते आस्तीर्य शेषमभजत्कल्पान्ते भगवान् प्रभु तदा द्वावसुरौ घोरौ विख्यातौ मधुकैडभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। स नाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभु ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सा त्वं सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमल्स्यन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी। प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पादात्तियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वर विष्णु शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमिद्धं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैडभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधं च क्रियतामस्य हन्तुमेतौ महासुरौ। ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैडभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तधोरस निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात्ततः सददृशे च तौ
मधुकैडभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्तेक्षणौ हन्तुं ब्रह्माणं जनितोद्यमौ समुद्धाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभु तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोऽस्मत्तो व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धि वृतं मया ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गतितो भगवान् कमलेक्षण प्रीतौ स्वस्तव युद्धेन श्लाघ्यस्त्वं मृत्युरावयोः कावां जहि न यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः हत्वा तु भगवान् विष्णुस्तावुभौ मधुकैडभौ विनाशयद्भयं घोरं ब्रह्मणो व्यक्तजन्मनः तयोस्तु मेधसा राजन् विष्णुना कल्पिता मही मेदिनीति ततः संज्ञामवापेद्धं वसुन्धरा चतुर्मुखस्तु भगवान् ससर्ज विविधाः प्रजाः यथा पूर्वेषु सर्गेषु केशवेनाभिरक्षितः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूय शृणु वदामि ते इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैडभवधो नाम प्रथमोऽध्यायः।